उद्भवः क्षोभणो देव उद्भवः क्षोभणो देव उद्भवः क्षोभणो देव श्रीगर्भः परमेश्वरः श्रीगर्भः परमेश्वरः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता करणं कारणं कर्ता करणं कारणं कर्ता विकर्ता गहनो गुहः विकर्ता गहनो गुहः विकर्ता गहनो गुहः व्यवसायो व्यवस्थान व्यवसायो व्यवस्थान व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः संस्थानस्थानदो ध्रुवः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टः परर्धिः परमस्पष्टः परर्धिः परमस्पष्टः तुष्टः पुष्टः शुभे क्षणः तुष्टः पुष्टः शुभे क्षणः तुष्टः पुष्टः शुभे क्षणः रामो विरामो विरतो रामो विरामो विरतो रामो विरामो विरतो मार्गो नेयो नयो नयः मार्गो नेयो नयो नयः मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो वीरशक्तिमतां श्रेष्ठो वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः धर्मो धर्मविदुत्तमः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः वैकुण्ठः पुरुषः प्राण वैकुण्ठः पुरुषः प्राण प्राणदः प्रणवः पृथुः प्राणदः प्रणवः पृथुः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो हिरण्यगर्भः शत्रुघ्नो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः व्याप्तो वायुरधोक्षजः व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः ऋतुः सुदर्शनः कालः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः परमेष्ठी परिग्रहः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो उग्रः संवत्सरो दक्षो उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विश्रामो विश्वदक्षिणः विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु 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 प्रमाणं बीजमव्ययम् प्रमाणं बीजमव्ययम् प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो अर्थोऽनर्थो महाकोशो अर्थोऽनर्थो महाकोशो महाभोगो महाधनः महाभोगो महाधनः महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूः अनिर्विण्णस्थविष्ठो भूः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः धर्मयूपो महामखः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री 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 क्षमः क्षामः समीहनः क्षमः क्षामः समीहनः क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च
यज्ञयुज्यो महेज्यश्च यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः क्रतुः सत्रं सताङ्गतिः क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वदर्शी विमुक्तात्मा सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सर्वज्ञो ज्ञानमुत्तमम् सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुव्रतः सुमुखः सूक्ष्मः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् सुघोषः सुखदः सुहृत् सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो मनोहरो जितक्रोधो मनोहरो जितक्रोधो वीरबाहुर्विदारणः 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 स्वापनस्ववशो व्यापी स्वापनस्ववशो व्यापी स्वापनस्ववशो व्यापी नैकात्मानैककर्मकृत् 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 वत्सरो वत्सलो वत्सी वत्सरो वत्सलो वत्सी वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः रत्नगर्भो धनेश्वरः रत्नगर्भो धनेश्वरः